नमः सर्वेभ्यः। प्रार्थनाश्लोकम् उक्त्वा प्रारम्भं कुर्याम। वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अद्य नत्वस्य विषये पठिष्यामः। एकनिमिषम् अहं स्लैड् शेर् करोमि। नत्वम् नत्वम् एकः हल् सन्धिः। यथा जष्ट्वं छत्वम् एकः हल् सन्धिः, तथा नत्वमपि एकः हल् सन्धिः। हल् सन्धेः नियमाः अष्टाध्याय्याम् अष्टम अध्याये सन्ति। नत्वप्रकरणे अपि तत्रैव अस्ति। प्रकरणम् इत्युक्ते सूत्राणां समूहः। बहूनि सूत्राणि नत्वप्रकरणे सन्ति। अतः पाणिनिमहर्षिणा सर्वाणि सूत्राणि एकत्र स्थापितानि। नत्वप्रकरणे सः नत्वसम्बन्ध सर्वाणि सूत्राणि स्थापितवान्। तस्मिन् प्रकरणे यथा मया पूर्वम् उक्तं 39 सूत्राणि सन्ति। अष्टम अध्यायस्य चतुर्थपादे प्रथमसूत्रात् आरभ्य 39 पर्यन्तं सर्वाणि सूत्राणि नत्वस्य सूत्राणि एव। नत्वप्रकरणे विधायकसूत्राणि निषेधसूत्राणि च सन्ति। विधायकसूत्रं येन सूत्रेण नत्वं भवति तत् सूत्रं विधायकसूत्रम्। येन सूत्रेण नत्वं न भवति तत् सूत्रं निषेधसूत्रम्। निषेधसूत्रस्य अन्यत् नाम अपवादसूत्रम्। अपवादः इत्युक्ते एक्सेप्शन्। अत्र 7 विधायकसूत्राणि सन्ति। तस्मिन् विषये वयं पठिष्यामः। अनेकानि सूत्राणि सन्ति, किन्तु वयं संस्कृतभारत्याः पुस्तके नत्वनिजन्तम् एकं पुस्तकम् अस्ति। तस्मिन् पुस्तके एतानि सूत्राणि सन्ति। अतः वयं केवलं 7 सूत्राणि पठिष्यामः विधायकसूत्राणि विषये। तदनन्तरं निषेधसूत्राणि 4 सूत्राणि। अत्र रसाभ्यां नोनः समानपदे प्रथमं सूत्रं भवति। अट्कुप् वाङ्नुं व्यवायेति द्वितीयं सूत्रं। सूत्रद्वयमपि अतिमुख्यं सूत्रम्। यद्यपि 39 सूत्राणि सन्ति, तथापि द्वयस्य सामान्यसूत्रद्वयस्य प्रसक्तिः सर्वेषु सूत्रेषु दृश्यते। अतः सूत्रद्वयमपि अतिमुख्यम्। तयोः प्रसक्तिः वयं सर्वेषु सूत्रेषु द्रष्टुं शक्नुमः। अत्र रसाभ्यां नोनः समानपदे इति प्रथमः नियमः। तस्य अर्थः कः? यदि रेपात् शकारात् वा दन्तव्यनकारः अस्ति, तर्हि दन्तव्यनकारस्य स्थाने मूर्धन्यनकारः आदेशः भवति। समानपदे मुख्यं सूत्रे समानपदे इति अस्ति। समानपदे इत्युक्ते एकस्मिन् पदे, अखण्डपदे, असमस्तपदे इति अर्थः।
अतः एकस्मिन् पदे एव निमित्तवर्णः अपि भवितव्यं, दन्तव्यनकारः अपि भवितव्यम्। यदा रेपात् वा शकारात् वा परं दन्तव्यनकारः वर्तते चेत् तस्मिन् स्थाने मूर्धन्यनकारः आदेशः भवति समानपदे। उदाहरणं पश्यामः। तत्र पूर्णः इति अस्ति, रेपः अस्ति, तदनन्तरं साक्षात् अनन्तरं नकारः अस्ति। साक्षात् अनन्तरम् इत्युक्ते रेपात् अनन्तरं झटिति नकारः आगच्छति। अत्र रेपः नकारयोः मध्ये किमपि अन्ये वर्णाः नास्ति, रेपः अस्ति, झटिति नकारः आगच्छति, अतः पूर्णः इति भवति। पूर्णः पूर्णः इति भवति। तादृशमेव मुष्णाति, तत्र शकारः अस्ति, शकारात् परं साक्षात् अनन्तरं नकारः अस्ति, दन्तव्यनकारः अस्ति, अतः नत्वं भवति, मुष्णाति, मुष्णाति इति भवति। अत्र सूत्रे केवलं रेपः शकारः अस्ति, ऋकारस्य विषये किमपि नास्ति, किन्तु वयं जानीमः ऋकारः ऋकारः भवति चेदपि नत्वं भवति इति। वार्तिकायाम् अस्ति, अत्र एकं वार्तिकमपि ज्ञातव्यं। ऋवर्णात् नस्य नत्वं वाच्यम्। अत्र ऋकारः एव दृश्यते, अतः अस्माभिः अवगन्तव्यं तत्र दीर्घ ऋकारः अपि वर्तते इति। केवलं ह्रस्वऋकारः न, दीर्घ ऋकारः अपि भवति। ऋकारात् ऋकारात् परस्य, क्षम्यतां, ऋकारात् ऋकारात् परस्य अपि नकारस्य नकारादेशः भवति। उदाहरणं पश्यामः। तिसृणाम् इति अस्ति, तत्रापि तादृशमेव, यथा वयं दृष्टवन्तः। रेपः साक्षात् अनन्तरं नकारः भवति, शकारात् अनन्तरं साक्षात् अनन्तरं नकारः भवति, तादृशम् अत्रापि ऋकारः तदनन्तरं नकारः आसीत्, दन्तव्यनकारः आसीत्, नत्वस्य कारणेन ऋकारः आदेशः भवति। ऋकारः तत्रापि तादृशमेव। अतः कदा समानपदे नत्वं भवति इति प्रश्नस्य उत्तरं नकारात् पूर्वं रेपः शकारः ऋकारः ऋकारः वर्णेषु कश्चित् एकः वर्णः समानपदे एकस्मिन् पदे अस्ति चेत् नत्वं भवति। उदाहरणं पर्णम् उष्णं तृणं पितॄणां। समानपदे इत्युक्ते अखण्डपदे, असमस्तपदे, एकस्मिन् पदे। रेपः शकारः ऋकारः ऋकारः। व्याकरणे एते वर्णाः निमित्तवर्णाः इति उच्यते। निमित्तवर्णाः इत्युक्ते हेतुः, कारणकर्ता, कारणं। रेपः अस्ति, अतः एव कर्णः तत्र नत्वं भवति। शकारः अस्ति, अतः एव विष्णुः इति तत्र नत्वं भवति। तादृशम्। अतः रेपः शकारः ऋकारः ऋकारः एतेषु वर्णेषु किमपि एकः वर्णः अस्ति चेत् नत्वं भवति, नास्ति चेत् नत्वं न भवति। उच्चारणस्थानं पञ्चस्थानानि सन्ति। कण्ठः, तालव्यः, मूर्धा, दन्ताः, ओष्ठम् इति। अत्र निमित्तवर्णाः, तेषाम् उच्चारणस्थानं मूर्धा। मूर्धन्यनकारस्य उच्चारणस्थानमपि मूर्धा, अतः एव नाम मूर्धन्यनकारः इति। उच्चारणस्थानं मूर्धा। किन्तु दन्तव्यनकारस्य उच्चारणस्थानं
दन्ताः। अतः एव वयं तत्र नकारस्य स्थाने नकारः आदेशः भवति। अतः एव तत्र नत्वं भवति। नकारः इति परिवर्तनं भवति। किमर्थं चेत् उच्चारणसरलार्थम्। अत्र यदा उच्चारणस्थानं सामान्यं भवति, उच्चारणं सरलं भवति। अतः सरल उच्चारणार्थम् एव नत्वं भवति। नकारः नकारः इति परिवर्तनं भवति। किमर्थम्? अत्र निमित्तवर्णाः उच्चारणस्थानं मूर्धा, मूर्धन्यनकारस्थानम् अपि मूर्धा। उच्चारणस्थानं समानम्। अतः अत्र उदाहरणमपि अस्ति, पश्यामः। रेपः नकारात् पूर्वम् अस्ति चेत् तत्र परिवर्तनं भवति। दन्तव्यनकारः मूर्धन्यनकारः इति भवति। वर्णः, चूर्णं, पर्णं, विष्णुः, उष्णं, कृष्णः, तृणं, शृणोति, पितॄणां। सर्वत्र अत्र नकारात् पूर्वमेव निमित्तवर्णः अस्ति। समानपदे अस्ति। तृणम् इति एकमेव पदं किल? पितॄणां, विष्णुः, वर्णः। खण्डं न कर्तुं शक्नुमः। कार्यक्रमेण तत्र किं भवति? कार्यम् इति एकं पदमस्ति, क्रमेण इति एकं पदमस्ति, पदद्वयमस्ति। किन्तु अत्र चूर्णं केवलम् एकमेव पदं, तस्य खण्डनं वयं न कर्तुं शक्नुमः। अतः अखण्डपदम् इति नाम। समानपदम्, असमस्तपदम्। अत्र केचन पदानि सन्ति। गणः, बाणः, निपुणः, वीणा। सर्वेषु पदेषु नकारः अस्ति, किन्तु नत्वं भवति वा? नत्वस्य कारणेन एव अत्र नकारः अस्ति वा? न। पदस्य स्वभावः, अतः अत्र नकारः अस्ति। नत्वस्य कारणेन न। वयं किमर्थं निश्चयेन वक्तुं शक्नुमः? अत्र निमित्तवर्णः अस्ति वा इति द्रष्टव्यम्। निमित्तवर्णः नास्ति, अतः नत्वमपि न भवति। रेपः, शकारः, ऋकारः, ऋकारः, एतेषु किमपि एकः वर्णः अस्ति चेदेव नत्वं भवति। तत्र कुत्रापि निमित्तवर्णाः नास्ति, अतः नत्वं न भवति। द्वितीय नियमः अस्कुप् वाङ्नु व्यवायेति। व्यवाये इत्युक्ते मध्ये। कयोः मध्ये? निमित्तवर्ण नकारयोः मध्ये। अत्र पूर्वं वयं पठितवन्तः, साक्षात् अनन्तरं नकारः भवति। निमित्तवर्णः अस्ति, साक्षात् अनन्तरं झटिति मध्ये किमपि अन्ये वर्णाः नास्ति, तत्र नकारः अस्ति, दन्तव्यनकारः अस्ति। तस्मिन् समये निमित्तवर्णः अस्ति, अतः नकारादेशः भवति। अतः तस्मिन् सूत्रे, पूर्वसूत्रे मध्ये किमपि अन्ये वर्णाः न भवति इति अस्माभिः अवगन्तव्यम्। द्वितीयसूत्रं किं वदति? मध्ये केचन वर्णाः भवितुम् अर्हन्ति। के वर्णाः? अट्, कु, पु, आङ्, नुम्। अत्र कुप्वाङ्, कु, पु, आङ्, यन् सन्धि कारणेन वाङ् इति अस्ति, कुप्वाङ् इति अस्ति। कु, पु, आङ्, ये सर्वे अव्यवधायकवर्णाः इति उच्यते। ये वर्णाः
निमित्तवर्ण नकारयोः मध्ये भवितुम् अर्हन्ति ते वर्णाः अव्यवधायकवर्णाः इति उच्यते। अव्यवधायकवर्णाः इत्युक्ते नत्वस्य बाधककार्यं न करोति। बाधकं न करोति। कस्य बाधकं न करोति? नत्वस्य बाधकं न करोति। अतः ते वर्णाः अव्यवधायकवर्णाः। अट् इति प्रत्याहारः। अत्र अच् योगः हट्। अच् इत्युक्ते स्वराः ऐ उन् ऋल् ए ओङ् ऐ औच् स्वराः। हट् इत्युक्ते हकार यकार वकार रेपः। को इत्युक्ते कवर्गः। कवर्गीय सर्वाः वर्णाः कु इति उच्यते। पु इत्युक्ते पवर्गः। पवर्गस्य सर्वाः वर्णाः। आङ् इत्युक्ते इङ् इति संज्ञा आ एव अवशिष्यते। आ इति उपसर्गः। नुम् इत्युक्ते अनुस्वारः। न तु नकारस्य आगमः। कस्मिंश्चित् सूत्रे नुम् इत्युक्ते नकारस्य आगमः, किन्तु एतस्मिन् सूत्रे नुम् इत्युक्ते अनुस्वारः, न तु नकारस्य आगमः। अतः ये वर्णाः सर्वे अपि अव्यवधायकवर्णाः, न बाधकं करोति, अतः अव्यवधायकवर्णाः। ये वर्णाः नत्वकार्यस्य बाधकं करोति ते वर्णाः व्यवधायकवर्णाः। च वर्गः, ट वर्गः, त वर्गः, तदनन्तरं ल श स, ये सर्वे अपि व्यवधायकवर्णाः, बाधकवर्णाः। अव्यवधायकवर्णाः इत्युक्ते न बाधकं करोति, व्यवधायकवर्णाः इत्युक्ते बाधकं करोति, नत्वम् अतः न भवति। व्यवधायकवर्णेन नत्वं न भवति। अत्र पश्यन्तु, वर्गीयवर्णाः सन्ति। तत्र प्रथमवर्गः, अन्तिमवर्गः, तत् अव्यवधायकवर्णाः। प्रथमवर्गः, अन्तिमवर्गः, क प कु पु, तदनन्तरं यकार र व श ह। हवाय् इत्यपि वयं तादृशमपि स्मर्तुं शक्नुमः। यदा अहं पूर्वं सूत्रं न पठितवती तस्मिन् समये स्मर्तुम् अहम् एतादृशम् एव करोमि। किमपि तत्र सम्बन्धः किमपि भवति वा, कीदृशम् अहं स्मर्तुं शक्नोमि, एतादृशम् अहं चिन्तयामि। स्वराः इत्युक्ते सङ्गीतम् इत्यपि अर्थः अस्ति। अतः अहं कल्पना करोमि, अहं किमपि गीतं शृणोमि, तस्मिन् समये मम हस्ते कप् अस्ति, चषकः अस्ति, कप्, अहं चायं पिबामि इति अहं चिन्तयामि। तदनन्तरं हवाय्, अहं हवाय् इति एकं स्थलमस्ति खलु, तत्र अस्मि इत्येव अहं चिन्तयामि। अतः स्वराः कप् हवाय्। अहं सङ्गीतं शृणोमि, चायं पिबामि, तस्मिन् समये कप् अस्ति मम हस्ते। तदनन्तरम् अहं हवायि इति किमपि स्थले अस्मि, तादृशम् अहं चिन्तयामि। अतः अहं सुलभेन स्मर्तुं शक्तवती। इदानीम् अहं सूत्रं जानामि, किन्तु यदा अहं प्रथमवारं पठितवती तस्मिन् समये किञ्चित् कष्टम् अनुभवामि अहं। तस्मिन् समये एतादृशम् अहं किमपि सम्बन्धः अस्ति वा, तत्र किमपि कल्पना कृत्वा एतादृशम् अहं स्मरामि, तादृशम् अहं स्वराः कप् हवाय् इत्येव अहं पूर्वं स्मर्तवती। अस्तु, तादृशं भवन्तः अपि किमपि एकः विषयः एव स्मरन्तु।
अव्यवधायकवर्णाः नो चेत् व्यवधायकवर्णाः। सूत्रं जानन्ति चेत् सरलः भवति, अतः प्रयत्नं कुर्वन्तु। अट्कुप् वाङ्नुं व्यवायेति, व्यवाये इत्युक्ते मध्ये, अत्र निमित्तवर्ण नकारयोः मध्ये के वर्णाः भवितुम् अर्हन्ति इत्येव एतस्मिन् सूत्रे अस्ति। अत्र उदाहरणमपि पश्यामः। निमित्तवर्णः अस्ति, अत्र नकारः अस्ति, दन्तव्यनकारः अस्ति, मध्ये केचन वर्णाः भवितुम् अर्हन्ति। स्वराः यदा वयं पूर्वं दृष्टवन्तः तदा तथैव अस्ति तत्रापि। अट्टकूपु तस्मिन् विषये केचनानि उदाहरणानि सन्ति। रूप्यकाणि इति अस्ति, निमित्तवर्णः रेपः, प्रथमवर्णः एव निमित्तवर्णः भवति, अन्तिमवर्णः अत्र नकारः अस्ति, अन्तिमवर्णः न ईकारः अस्ति। तदनन्तरं निमित्तवर्णः दन्तव्यनकारः मध्ये ये वर्णाः सन्ति ते वर्णाः अव्यवधायकवर्णाः वा इति पश्यन्तु, परिशीलयन्तु। ऊकारः स्वरः, पकारः पवर्गः, यकारः हवाय् हकार वकार यकार, तदनन्तरम् अकारः स्वरः, कवर्गीयः क, आस्वरः, अतः सर्वे अपि अव्यवधायकवर्णाः एव, अतः नत्वं भवति। शकारः, तत्र किम् अस्ति? शकारः अत्र निमित्तवर्णः, नकारः अस्ति, मध्ये मकारः अकारः, मकारः इति पावर्गीयवर्णः, तदनन्तरं स्वरः अस्ति, अतः अव्यवधायकवर्णाः एव सन्ति मध्ये, नत्वं भवति। तादृशं ऋकारः, अत्र मध्ये हकारः अस्ति, इकारः अस्ति, हवाय्, अतः हकार अपि अव्यवधायकवर्णः एव, नत्वं भवति। अस्तु, उपसर्गः अपि अस्ति, आङ्, इङ् इति संज्ञा, अतः आ एव अवशिष्यते, उपसर्गः, आ उपसर्गः। केवलम् आ उपसर्गः मध्ये भवितुम् अर्हति, अन्ये उपसर्गाः आगच्छन्ति चेत् नत्वं न भवति। केवलम् आ उपसर्गः मध्ये आगच्छति चेत् नत्वं भवति। अत्र परि इति उपसर्गः अस्ति, तत्र निमित्तवर्णः रेपः अस्ति, तदनन्तरं मध्ये उपसर्गः आ अस्ति, तदनन्तरं नद्दम् इति अस्ति, नकारः अस्ति तत्र। अत्र यन् सन्धि भवति, इकारः अस्ति, आकारः अस्ति, अतः यन् सन्धि भवति। पर्यानद्दम्, पर्यानद्दम् इति भवति। किमर्थम्? अत्र आ उपसर्गः अस्ति, तदनन्तरम् इकारः अस्ति, अत्र यन् सन्धि कारणेन यकारः आगच्छति, यकारः अपि अव्यवधायकवर्णः एव, अतः नत्वं भवति। तादृशमेव निरानद्दम्, तत्रापि आ इति उपसर्गः मध्ये अस्ति, पूर्वं निमित्तवर्णः रेपः, तदनन्तरं दन्तव्यनकारः, निरानद्दम् इति नत्वं तत्र भवति। परि, आ नि, नि इति धातुः, क्षम्यताम्, परि तत्र रेपः अस्ति, निमित्तवर्णः, मध्ये उपसर्गः आ अस्ति, अतः रेपः नकारयोः मध्ये आ उपसर्गः अस्ति, आ उपसर्गः अस्ति चेदपि नत्वं भवति इति कारणेन पर्यानयति इति भवति, पर्यानयति। नुम्, नुम् इत्युक्ते अनुस्वारः,
बृंहणं तत्र नुम् इति अनुस्वारः अस्ति चेदपि नत्वं भवति, अतः बृंहणम् इति भवति। तत्र ऋकारः निमित्तवर्णः, दन्तव्य नकारः अस्ति, मध्ये अनुस्वारः अस्ति, हकारः अस्ति, हकारः हवाय् अतः हकारः भवति, आवर्गः अकारः स्वरः अतः नत्वं भवति। नुम् इत्युक्ते अनुस्वारः, न तु नकारस्य आगमः। अत्र अनुवृत्तिः एकः विषयमस्ति सूत्रस्य विषये। अट् कुप् वाङ् नुम् व्यवायेपि, एतस्मिन् सूत्रे केवलं के वर्णाः निमित्तवर्ण नकारयोः मध्ये के वर्णाः भवितुम् अर्हन्ति इति विषये एव सूत्रम् अस्ति। तत् किमपि अन्यविषयाः नास्ति। अन्यविषयाः इत्युक्ते निमित्तवर्णाः, तस्मिन् विषये किमपि नास्ति एतस्मिन् सूत्रे। आदेशः वर्णः नकारः, नकारस्य दन्तव्यनकारस्य स्थाने मूर्धन्यनकारः आदेशः भवति, तस्मिन् विषये अपि तत्र किमपि नास्ति। समानपदे भवति वा समस्तपदे भवति वा तस्मिन् विषये अपि एतस्मिन् सूत्रे नास्ति। वयं किमर्थं ज्ञातुं शक्नुमः? अत्र पूर्वसूत्रं रसाभ्यां नोणः समानपदे इति अस्ति। एतस्मिन् सूत्रे सर्वम् अस्ति। निमित्तवर्णाः के, तदनन्तरं समानपदं वा समस्तपदं वा, दन्तव्यनकारस्य स्थाने कः वर्णः आदेशः भवति, ये सर्वाः विषयाः तत्र अस्ति। रसाभ्यां नोणः इति पूर्वसूत्रे अस्ति, किन्तु एतस्मिन् सूत्रे नास्ति। उदाहरणं पश्यामः। अत्र रामेण इति अस्ति। अत्र अट्कुप् वाङ् नुम् व्यवाये अपि इति सूत्रेण किं भवति? मध्ये के वर्णाः सन्ति, निमित्तनकारयोः मध्ये के वर्णाः सन्ति इति एव वयं ज्ञातुं शक्नुमः। किन्तु निमित्तवर्णाः विषये अपि नास्ति, तत्र समस्तपदं वा समानपदं वा। अतः एकनिमिषम् एतत् सूत्रं पश्यन्तु। अट्कुप् वाङ् नुम् व्यवाये अपि इति अस्ति। अपि इति पदं मुख्यपदं तत्र। किमर्थं चेत् अहम् एकम् उदाहरणं ददामि। अहं वदामि अहमस्मि, मम पुत्री अपि मम समीपे अस्ति। अहं वदामि अहम् आम्रफलम् इच्छामि इति। मम पुत्री वदति अहमपि। सा सम्पूर्णवाक्यं न वदति। अहमपि आम्रफलम् इच्छामि इति सा न वदति। सा किं वदति? अहमपि, तावदेव सा वदति। किन्तु वयं सर्वे ज्ञातुं शक्नुमः अहमपि आम्रफलम् इच्छामि, मम पुत्री अपि आम्रफलम् इच्छति इति। किमर्थं? सा उक्तवती अहम् अपि। तादृशमेव एतस्मिन् सूत्रे अपि। अपि इत्युक्ते पूर्वसूत्रे कानि पदानि सन्ति तानि सर्वाणि एतस्मिन् सूत्रे स्वीकरणीयम् इति अर्थः। अतः रामेण इति पदस्य सूत्रं किं, नत्वं कथं भवति, केन सूत्रेण भवति इति प्रश्नस्य उत्तरं केवलम् अट्कुप् वाङ् नुम् व्यवायेपि नास्ति। तत्र रसाभ्यां नोणः समानपदे, तदनन्तरम् अट्कुप् वाङ् नुम् व्यवायेपि, सूत्रद्वयमपि तत्र आवश्यकम्। कर्णः इति अस्ति चेत् रेपः अस्ति, नकारः अस्ति, मध्ये किमपि अन्ये वर्णाः नास्ति, तत्र एकमेव सूत्रं भवति, रसाभ्यां नोणः समानपदे इति। किन्तु रामेण तत्र मध्ये अन्ये वर्णाः सन्ति, तदनन्तरं पूर्वसूत्रं रसाभ्यां नोणः
समानपदे इति सूत्रं द्वितीयसूत्रस्य अनुवृत्तिः भवति, अनुवृत्तिसूत्रं भवति। अतः नत्वप्रकरणे मुख्यविषयः अस्ति। सर्वेषु सूत्रेषु सर्वाणि पदानि न आगच्छति, सम्पूर्णतया सर्वाणि पदानि न आगच्छति। तत्र अस्माभिः किं करणीयं, केचनानि पदानि सूत्रात् स्वीकरणीयं। पूर्व किं सूत्रम् अस्ति, तत्र किमपि पदम् अस्ति वा, द्वितीयसूत्रे तस्य पदस्य आवश्यकम् अस्ति वा इति अस्माभिः द्रष्टव्यं। तदनन्तरं कानिचन पदानि आवश्यकं पूर्वसूत्रात् इति चेत् अस्माभिः तस्मात् सूत्रात् स्वीकरणीयम्। अतः रामेण इति पदं, तस्मिन् पदे नत्वं सूत्रद्वयस्य कारणेन भवति। रसाभ्यां नोनः समानपदे, तदनन्तरम् अट् कुप् वाङ् नुं व्यवायेति। अत्र अपि इति पदं पूर्वसूत्रस्य सर्वाणि पदानि आवश्यकम् इति सूचयति। अस्तु, रावणेन इति अस्ति। अत्र पूर्वं तत्रापि दन्तव्यनकारः एव आसीत्, नत्वस्य कारणेन तत्र नकारः आगच्छति। पूर्वं यदा द्वयवर्णाः अपि, वर्णद्वयमपि नकारः इति आसीत्, दन्तव्यनकारः इति आसीत्, वयं कथं जानीमः कस्य वर्णस्य नत्वं भवति इति? प्रथमः वर्णः, प्रथमः नकारः, प्रथमः दन्तव्यनकारस्य स्थाने एव आदेशः भवति। अतः प्रथमनकारः एव नकारः इति भवति। दन्तव्यनकारः मूर्धन्यनकारः इति भवति। अत्र द्वितीयनकारः न भवितुम् अर्हति खलु। पूर्वं यदा दन्तव्यनकारः आसीत् तत्तु व्यवधायकवर्णः एव, अतः द्वितीयनकारस्य अवकाशः एव नास्ति तत्र। अतः किमपि क्लेशः न भवति। प्रथमः नकारः दन्तव्यनकारः अस्ति चेत् तस्य एव नत्वं भवति इति अस्माभिः अवगन्तव्यम्। तदनन्तरं वृक्षेण इति अस्ति, तत्र निमित्तवर्णः, ऋकारः अपि तत्र निमित्तवर्णः इति अस्ति, शकारः अपि अस्ति, किन्तु किमपि एकः वर्णः एव निमित्तवर्णः भवति। अतः नकारस्य समीपे पार्श्वे यः वर्णः निमित्तवर्णः अस्ति सः वर्णः एव निमित्तवर्णः, नकारस्य निमित्तवर्णः इति भवति। अत्र नकारात् पूर्वं शकारः एव अस्ति, नकारस्य समीपे शकारः एव अस्ति, अतः शकारः एव निमित्तवर्णः, न तु ऋकारः। नत्वं कुत्र न भवति, तत्र सूत्रमस्ति, पदान्तस्य, निषेधसूत्रं। पदान्तस्य इति निषेधसूत्रम्। अत्र संख्या पश्यन्तु, 37 इति अस्ति। निषेधसूत्राणि सर्वे अपि अन्तिमे एव भवति। 35 आरभ्य इति चिन्तयामि, 35 आरभ्य 39 पर्यन्तं निषेधसूत्राणि एव सन्ति। पदान्तस्य, पदान्ते स्थितस्य नकारस्य नकारः न भवति। यदा अन्तिमवर्णः दन्तव्यनकारः अस्ति चेत् तत्र नत्वं नत्वं न भवति। उदाहरणार्थं पश्यन्तु, रामान्, वृक्षान्, हरीन्, गिरीन्, पितॄन्, भ्रातॄन्, सर्वे अपि द्वितीयाविभक्ति बहुवचनं। तत्र नकारः अन्तिमवर्णः, अतः नत्वं न भवति।
तथैव अकुर्वन्नपि अशृण्वन्नपि लङ्लकार प्रथमपुरुष बहुवचने अपि यदा नकारः अन्तिमे भवति तदा नत्वं न भवति। शत्रुरूपाणि चरन् कुर्वन् तादृशं नकारान्तशब्द संबोधन एकवचने मन्त्रिन् कर्मन् ब्रह्मन् तत्रापि नत्वं न भवति। अत्र रामान् इति पदं स्वीकुर्मः। अत्र निमित्तवर्णः रेपः अस्ति। रेपः नकारयोः मध्ये ये वर्णाः सन्ति ते सर्वे अपि अव्यवधायकवर्णाः, किन्तु तत्र तथापि नत्वं न भवति। यद्यपि निमित्तवर्णः अस्ति, यद्यपि तत्र अव्यवधायकवर्णाः सन्ति, तथापि नत्वं न भवति। किमर्थं? तत्र नकारः अन्तिमवर्णः, अतः न भवति। यद्यपि पदे नत्वनिमित्तक रेफः शकारः ऋकारः ऋकारः वा अस्ति, तथापि तस्य उपस्थितौ पदान्ते विद्यमानस्य नकारस्य नत्वं न भवति। यदा नकारवर्णात् अनन्तरं तावर्गस्य वर्णः भवति तदापि नत्वं न भवति। उदाहरणं कुर्वन्ति प्रथमपुरुष बहुवचने लट्लकारे कुर्वन्ति चरन्ति तरन्ति द्रक्ष्यन्ति। तत्र सर्वेषु पदेषु नकारात् अनन्तरं तावर्गः अस्ति। तावर्गीयस्य किमपि वर्णः अस्ति। ग्रन्थः दुष्यन्तः रुन्धः सर्वेषु पदेषु नकारात् अनन्तरं तावर्गस्य वर्णः एव अस्ति, अतः नत्वं न भवति। एतत् वयं पूर्वमेव दृष्टवन्तः। तृतीयः नियमः, निमित्तवर्णः नकारयोः मध्ये व्यवधायकवर्णाः सन्ति चेत्, बाधकवर्णाः सन्ति चेदपि नत्वं न भवति। अत्र पदान्तस्य इत्येव सूत्रस्य कारणेन प्रथमविषयः न भवति। द्वितीयविषये सूत्रमिति किमपि नास्ति। तृतीयविषये वयं पठितवन्तः अत्कुप् वाङ् व्यवायेपि इति सूत्रं। तेन कारणेन नत्वं न भवति, व्यवधायकवर्णाः सन्ति इति कारणेन। नत्वं विभक्तिषु कुत्र अस्ति? अत्र पुल्लिङ्गपदे उदाहरणार्थं रामः भीष्मः स्वीकुर्मः। तत्र तृतीयाविभक्ति एकवचने रामेण भीष्मेण, तादृशं षष्ठीविभक्ति बहुवचने रामाणां भीष्माणां, तत्र सर्वत्र नत्वं भवति। नपुंसकलिङ्गे यथा पुल्लिङ्गे तृतीयाविभक्ति एकवचने षष्ठी बहुवचने भवति, तादृशमेव नपुंसकलिङ्गे अपि, किन्तु तत्र प्रथमा विभक्ति बहुवचने द्वितीया विभक्ति बहुवचने अपि भवति नत्वं। पत्राणि पुष्पाणि तादृशम्। स्त्रीलिङ्गे केवलं षष्ठी विभक्ति बहुवचने, अतः त्रिषु लिङ्गेषु अपि षष्ठी विभक्ति बहुवचने भवति। तदनन्तरं पुल्लिङ्गे नपुंसकलिङ्गे तृतीया एकवचने षष्ठी बहुवचने, किन्तु नपुंसकलिङ्गे प्रथमा द्वितीया बहुवचने अपि भवति। तत्र किमपि एकम् उदाहरणं प्रथमसूत्रस्य विषये, द्वितीयसूत्रस्य विषये तादृशं वयं पश्यामः। तस्मिन् समये एव स्पष्टं भवति कुत्र प्रथमसूत्रम् आवश्यकं, कुत्र द्वितीयसूत्रम् आवश्यकम् इति। अत्र रमा इति अस्ति। रमाणां स्त्रीलिङ्ग षष्ठी बहुवचनं। तत्र रमाणाम् एव शुद्धम्, अत्र नत्वं भवति एव।
निमित्तवर्णः रेपः अस्ति। रेपः नकारात् मध्ये अव्यवधायकवर्णाः एव सन्ति। मकारः पवर्गीयस्य वर्णः, आकारः अस्ति, स्वरः, अतः नत्वं भवति। केन सूत्रेण नत्वं भवति? रसाभ्यां नो नः समानपदे तदनन्तरम् अट् कुप् वाङ् नुं व्यवायेति सूत्रद्वयस्य कारणेन तत्र नत्वं भवति। किन्तु तत्र पात्रेण इति अस्ति। तत्र रेपः अस्ति, साक्षात् अनन्तरं नकारः अस्ति, मध्ये किमपि क्षम्यतां, पात्रे तत्रापि अव्यवधायकवर्णः अस्ति, एकारः, तत्र तादृशं न भवति। किमपि अन्ये सूत्रः अस्ति वा? अहं प्रथमसूत्रमेव अस्ति चेत् सम्यक् भवति इति चिन्तितवती। तादृशम् उदाहरणमेव तत्र नास्ति। अस्तु, अनन्तरम् अहं योजयामि। कर्णेन स्वीकुर्मः। कर्णेन तत्र रेपः अस्ति, तदनन्तरं साक्षात् अनन्तरं नकारः अस्ति, मध्ये किमपि अन्ये वर्णाः नास्ति, अतः केवलं प्रथमसूत्रमेव तत्र भवति। प्रथमसूत्रस्य कारणेन एव तत्र नत्वं भवति। कर्णेन तत्र प्रथमसूत्रं रसाभ्यां नोनः समानपदे, तस्य सूत्रस्य कारणेन एव नत्वं तत्र भवति। अहं विस्मृतवती। सर्वेषु सूत्रेषु सर्वेषु पदेषु नत्वं न भवति। केचन पदानि यथा हंसानां तत्र नत्वं न भवति। बक, बकः, बकानां, बकानां, तत्र शशकानां, पर्वतेन, मालतीनां, तत्र मध्ये व्यवधायकवर्णाः सन्ति इति कारणेन नत्वं न भवति। अस्तु, एतावता वयं समानपदे नत्वं कथं भवति इति दृष्टवन्तः। इदानीं समासपदे, वस्तुतः समासपदे नत्वं न भवति, किन्तु विशिष्टानि सूत्राणि सन्ति, अतः तत्रापि नत्वं भवति एव। पूर्वपदात् संज्ञामगः, तत्र सूत्रद्वयमस्ति। पूर्वपदात् संज्ञायाम् इति एकं सूत्रमस्ति, तदनन्तरम् अगः, अगः इति निषेधसूत्रम्। पूर्वपदात् संज्ञायां विधायकसूत्रम्, अगः निषेधसूत्रम्, नत्वं न भवति। पूर्वं वयम् आदौ वयं पूर्वपदात् संज्ञायाम् इति विषये पश्यामः। संज्ञायां नत्वं भवति। संज्ञा इत्युक्ते नामपदं, नामकरणं। समासे नामपदमेव भवति। नामपदेषु एव, सुबन्तेषु एव समासः भवति। समासे तस्य अन्यत् नाम समस्तपदे। समानपदे भिन्नः, समस्तपदे भिन्नः। समानपदे इत्युक्ते असमस्तपदे। समानपदे भिन्नं रूपं, भिन्नरूपं, समस्तपदे भिन्नरूपं। भेदः अस्ति, अर्थे अपि भेदः अस्ति। संज्ञा इत्युक्ते नामकरणं। नेम्, किमपि ग्रन्थस्य नाम, पुरुषस्य नाम, महिलायाः नाम, यथा राम, मुरारी, रवि, ये सर्वे अपि नामकरणम्।
समासे पूर्वपदम् उत्तरपदम् इति भवति। पदद्वयं भवति, समासः खलु, अतः पदद्वयं भवति। समानपदे एकमेव पदं भवति, अखण्डपदं, किन्तु समासे पदद्वयं नो चेत् अधिकानि पदानि अपि भवन्ति एव। पदद्वयमेव स्वीकुर्मः। पूर्वपदम् उत्तरपदं। पूर्वपदे निमित्तवर्णः भवति, उत्तरपदे नत्वस्य कार्यं नित्यं भवति संज्ञायाम्। अतः पूर्वपदे किं द्रष्टव्यम्? अस्माभिः तत्र निमित्तवर्णः अस्ति वा, पूर्वपदे निमित्तवर्णः अस्ति वा इति द्रष्टव्यम्। उत्तरपदे नत्वं भवति, नत्वस्य कार्यं भवति। अतः रामायणं प्रसिद्ध उदाहरणं। राम योगः अयनम् इति अस्ति। रामायणं, राम क्षम्यतां, पूर्वपदम्, अयनम् इति उत्तरपदं। पूर्वपदे निमित्तवर्णः अस्ति वा? रेपः इति निमित्तवर्णः अस्ति। अत्र उत्तरपदे नकारः अस्ति। मध्ये अन्ये वर्णाः सन्ति, ते सर्वे अव्यवधायकवर्णाः एव। अतः नत्वं भवति, रामायणम् इति भवति। रामायणं ग्रन्थस्य नाम। अस्माभिः स्मर्तव्यं, सम्पूर्णपदं नामकरणम् अस्ति चेदेव नत्वं भवति। अत्र रामायणम् इति नामकरणम् एव, किमपि ग्रन्थस्य नाम, अतः एव तत्र नत्वं भवति। अत्र नामकरणं सम्पूर्णतया नामकरणं नास्ति चेत् नत्वं न भवति, अस्माभिः स्मर्तव्यम्। शूर्पयोगः नका, शूर्पणखा। अत्र शूर्प इत्यपि नामपदं, नका इत्यपि नामपदं। सम्पूर्णतया किमपि महिलायाः नाम, रावणस्य भगिन्याः नाम शूर्पणखा। सम्पूर्णतया यदा वयं पश्यामः नामकरणम् एव, अतः तत्र नत्वं भवति। शूर्प पूर्वपदं, तत्र रेपः अस्ति, निमित्तवर्णः अस्ति। तदनन्तरम् उत्तरपदे दन्तव्यनकारः अस्ति, अतः नत्वस्य कार्यं भवति। मध्ये पकारः अस्ति, तदपि अव्यवधायकवर्णाः एव, अतः नत्वं भवति। एतस्मिन् सूत्रे अपि अनुवृत्तिः भवति। यथा अट्कुप् वाङ्नुं व्यवायेपि इति सूत्रे रसाभ्यां नोणः समानपदे तस्य अनुवृत्तिसूत्रं भवति, तादृशम् अत्रापि रसाभ्यां नोणः भवति, किन्तु समानपदे विहाय। किमर्थं समानपदे न आगच्छति? समासस्य सूत्रं, तत्र समानपदं न भवति खलु, अतः केचन पदानि एव स्वीकुर्मः। सम्पूर्णतया वयं सूत्रं न स्वीकुर्मः एतस्मिन् सूत्रे। अत्र अट्कुप् वाङ्नुं व्यवायेपि इति सूत्रे वयं सम्पूर्णतया स्वीकृतवन्तः। रसाभ्यां नोणः समानपदे इति सम्पूर्णसूत्रं स्वीकृतवन्तः, किन्तु एतस्मिन् सूत्रे समाससूत्रम् इति कारणेन समानपदे विहाय अन्यानि पदानि स्वीकुर्मः। रसाभ्यां भवति, नो भवति, नः भवति। तदनन्तरम् अट्कुप् वाङ्नुं व्यवायेपि, व्यवाये पर्याप्तम्, अपि न आवश्यकम्। ये सर्वाणि सूत्राणि स्वीकृत्य तदनन्तरं पूर्वपदात् संज्ञा मगः, एतत् सूत्रं भवति। अतः शूर्पणखा रामायणं कथं भवति
केन सूत्रेण भवति इति प्रश्नस्य उत्तरं रसाभ्यां नोनः तदनन्तरम् अट्कुप्वाङ्नं व्यवायेपि तदनन्तरं पूर्वपदात् संज्ञामगः समानपदे न लेखनीयं तत् विहाय अन्यानि पदानि सर्वे अपि आगच्छति द्रु योगः नसः नसः इत्युक्ते नासिका कस्यचित् नाम द्रुनसः कस्यचित् पुरुषस्य नाम द्रुनसः तस्य नासिका बृहत् अस्ति अतः तस्य नाम द्रुनसः इति अस्ति तत्र पूर्वपदे रेपः अस्ति उत्तरपदे नकारः अस्ति मध्ये अपि अव्यवधायकवर्णः एव अस्ति उकारः अस्ति अतः नत्वं भवति द्रुनसः इति कस्यचित् नाम इति कारणेन एव तत्र नत्वं भवति नामः नास्ति चेत् नामकरणं नास्ति चेत् नत्वं न भवति एव करनसः तत्रापि तादृशमेव कर इत्युक्ते तीक्ष्णा शार्प् नोस् तस्मिन् अर्थे अस्ति कस्यचित् पुरुषस्य नाम करनसः अतः तत्र नत्वं भवति तत्र सर्वेषु पदेषु पश्यन्तु रामायणं नास्ति रामः इत्युक्ते पुरुषस्य नाम अयनम् इत्युक्ते मार्गः रामः किं मार्गं अनुसृतवान् तस्मिन् विषये कथा अस्ति रामायणे इति कारणेन रामायणम् इति नाम तस्य ग्रन्थस्य नाम अत्र शूर्पणखा तत्र शूर्पः इति विशेषणं शूर्पणखा इति महिलायाः नखाः कथं दृश्यते चेत् शूर्पाणि इव दृश्यते शूर्पाणि इव अस्ति शूर्पाणि इत्युक्ते they use the billowing basket, I believe. In Tamil we call it moram to segregate the rice and the dust. They do like this so that the dust and the rice gets segregated. So that is called shurpam. Shurpam ityukte billowing basket, I believe. So महिलायाः नखा कथमस्ति तस्य नखाः शूर्पमिव अस्ति शूर्पाणिव अस्ति अतः एव तस्य नाम शूर्पणखा शूर्पणखा इति रावणस्य भगिन्यायाः नाम शूर्पणखा इति सम्पूर्णतया नामकरणम् इति कारणेन तत्र नत्वं भवति अतः शूर्पः इति विशेष्यं यथा नीलकण्ठः इति अस्ति चेत् नील इति अत्र विशेष्यं भवति खलु तादृशं तत्रापि द्रुनसः द्रु इत्युक्ते बृहत् इति अर्थः बृहत् इति अर्थः कस्यचित् पुरुषस्य नासिका बृहत् अस्ति अतः एव तस्य नाम द्रुनसः इति अस्ति करनसः अपि तत्र कर अपि विशेष्यमेव कस्यचित् पुरुषस्य नासिका तीक्ष्णा अस्ति शार्प् नोस् अतः तस्य नाम करनसः ये सर्वे अपि नामकरणम् अत्र विशेष्यम् अस्ति एव द्वौ अपि नामपदमेव शूर्प अपि नामपदं नख अपि नामपदं सुबन्तेषु एव समासः भवति तत्र सम्पूर्णतया वयं यदा पश्यामः तदा शूर्पणखा इति किमपि नामकरणम् अतः एव तत्र नत्वं भवति नामकरणं नास्ति चेत् नत्वं न भवति अतः समासे किं भवति पूर्वपदे निमित्तवर्णः उत्तरपदे नत्वस्य कार्यं भवति पूर्वपदात् इति अस्ति इति कारणेन वयम् अवगन्तुं शक्नुमः एतत् सूत्रं समासस्य विषये अस्ति किमर्थं चेत् पूर्वपदम् उत्तरपदम् इति समासे एव भवति अतः पूर्वपदात् इत्युक्ते समासस्य सूत्रम्
अत्र येषु समासेषु पूर्वपदे रेपः अस्ति, उत्तरपदे नकारः अस्ति, अतः नत्वं भवति। रसाभ्यां नोनः इति सूत्रे अपि नत्वं नित्यं भवति। अट्कुप् वाङ्नुं व्यवायेपि इति सूत्रे अपि नत्वं नित्यं भवति। अत्र पूर्वपदात् संज्ञायाम् इति सूत्रे अपि नत्वं नित्यं भवति। किन्तु अत्र अगः इति अस्ति। पूर्वपदात् संज्ञाम् अगः। पूर्वपदात् संज्ञा इति एकं सूत्रं, तत्र नत्वं नित्यं भवति। अगः इति अस्ति, पृथक् कृत्वा सूत्रं वयं यदा पृथक् कुर्मः, पृथक् पृथक् कृत्वा किं भवति, सूत्रद्वयम् अस्ति तत्र। तृतीयसूत्रम् अगः। उदाहरणं पश्यामः। ऋक् योगः अयनम्। तत्र पूर्वपदे निमित्तवर्णः अस्ति, उत्तरपदे नकारः अस्ति। मध्ये ये वर्णाः सन्ति ते सर्वे अपि अव्यवधायकवर्णाः एव। किन्तु तथापि यद्यपि निमित्तवर्णः अस्ति, यद्यपि अत्र उत्तरपदे नकारः अस्ति, यद्यपि अत्र मध्ये अव्यवधायकवर्णाः सन्ति, तथापि नत्वं न भवति। किमर्थं? सूत्रमस्ति अगः इति। अतः अत्र ऋक् योगः अयनं। क वर्णस्य स्थाने घकारः आगच्छति जष्ट्वसन्धिकारणेन, अतः ऋगायणम् इति भवति। ऋगायणम् एव, ऋगायणं न, ऋगायणं किमपि ग्रन्थस्य नाम। तत्र ग वर्गः, केवलं ग वर्णः। क वर्गीय अन्ये वर्णाः भवन्ति चेत् नत्वं भवति। केवलं ग एव। तत्र पूर्वपदे अन्तिमवर्णः गकारः अस्ति चेत् नत्वं न भवति। अत्र केवलं गवर्णस्य एव। कवर्गीय अन्ये वर्णाः अत्र सन्ति चेत् नत्वं भवति। केवलं गवर्णः एव अस्ति चेत्, पूर्वपदे अन्तिमवर्णः गवर्णः अस्ति चेत् नत्वं न भवति। अतः एव अगः इति अस्ति। केवलं गवर्णः। निषेधसूत्रम् एतत् सूत्रं निषेधसूत्रम्। अस्तु, तावदेव। अतः वयं त्रीणि सूत्राणि दृष्टवन्तः। प्रथमं सूत्रं रसाभ्यां नोनः समानपदे। अत्र वार्तिका अपि अस्ति, अतः ऋकारः ऋकारः भवति चेदपि नत्वं न भवति। तदनन्तरं मध्ये निमित्तवर्णनकारयोः मध्ये के वर्णाः भवितुम् अर्हन्ति, अव्यवधायकवर्णाः सन्ति चेदेव नत्वं भवति। तदनन्तरं पदान्तस्य निषेधसूत्रं, पदान्तस्य अपि निषेधसूत्रम्, अगः अपि निषेधसूत्रं। सूत्रद्वयस्य कारणेन नत्वं न भवति। पदान्तस्य इति सूत्रेण पदस्य अन्तिमवर्णः नकारः अस्ति चेत्, यथा रामन् नो चेत् हरीन्, तत्र नकारः अन्तिमवर्णः अस्ति। क्षम्यतां, रामन् नास्ति, रामान्, रामान् हरीन्, तत्र नकारः अन्तिमवर्णः अस्ति, अतः नत्वं न भवति। तदनन्तरं तावर्गः, नकारात् अनन्तरं तावर्गीयवर्णः किमपि अस्ति चेदपि नत्वं न भवति।
पूर्वपदात् संज्ञायाम् अगः एतत् सूत्रं समाससूत्रम्। पूर्वसूत्रं रसाभ्यां तदनन्तरम् अट्कुप् द्वयमपि समानपदे भवति, अतः असमस्तपदस्य सूत्रम्। किन्तु पूर्वपदात् संज्ञामगः तत्र पूर्वपदात् इति अस्ति इति कारणेन समासस्य सूत्रं। तत्र सूत्रद्वयमस्ति। पूर्वपदात् संज्ञामगः इति सूत्रे सूत्रद्वयमस्ति। पृथक् कृत्वा किं भवति? पूर्वपदात् संज्ञायाम् इति एकं सूत्रं भवति। तत् सूत्रं विधायकसूत्रम्, अगः इति सूत्रं निषेधसूत्रम्। तावदेव। अस्तु, मङ्गल श्लोकं वदामि, समापयामः। किमपि प्रश्नः संशयः अस्ति चेत् पृच्छन्तु। चाट् मध्ये अपि प्रष्टुं शक्नुवन्ति। धन्यवादः। श्लोकं वदामि, समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ। धन्यवादः।